नमो नमः। अधुना अष्टादशाध्यायस्य नवषष्टिः श्लोकः पठ्यते, कथ्यते, प्रस्तूयते। न च तस्मात् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता, न च मे तस्मात् अन्यः प्रियतरो भुवि। न च तस्मात् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता, न च मे तस्मात् अन्यः प्रियतरो भुवि। न च तस्मात् मनुष्येषु कश्चित् मे प्रियकृत्तमः, यः मनुष्यः मयि परां भक्तिं स्थापयति, मम गुणानां कीर्तनं करोति, मम उत्तमानां शिक्षानां प्रचारं करोति, जनेषु कथयति, जनान् प्रबोधयति, एतादृशः मनुष्यः मम प्रियः भवति। भविता न च मे तस्मात् अन्यः प्रियतरः भुवि। एनं मनुष्यं विहाय अपरः कश्चित् मम प्रियः न भवति, यः मयि भक्तिशीलः, मम गुणकीर्तनरतः, मम तत्त्वप्रसारकः, मम तत्त्वशिक्षापकः अस्ति। अर्थात् अत्र परमात्मनि ये भक्तिं स्थापयन्ति तेषां प्रशंसा क्रियते। ये परमात्मनः दिव्यान् गुणान्, दिव्याः चेतनाः जनेषु विस्तारयन्ति, जनान् प्रबोधयन्ति, जनान् कथयन्ति, तेऽपि विशिष्टाः पुरुषाः, तेऽपि परमात्मनः विशेषरूपेण प्रियाः इति अस्मिन् श्लोके कथितमस्ति। भविता न च मे तस्मात् अन्यः प्रियतरौ भुवि। अस्मिन् संसारे एतादृशं मनुष्यं विहाय अपरः कश्चित् परमात्मनः प्रियः न भवति। अर्थात् परमात्मनि भक्तिशीलः परमात्मनः प्रियः भवति, परमात्मनः गुणम् अन्येषु ये कथयन्ति ते अपि परमात्मनः प्रियाः इति भाव्यं। नमो नमः।